रामो राजमणि सदा विजयते रामं रमेशं भजे। रामेणान्यहता निशाचरचमो रामाय तस्मै नमः। रामन्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। श्रीरामचन्द्राय नमः। श्रीरामगीता प्रारम्भ। ततो जगन्मङ्गलमङ्गलात्मना विधाय रामायणकीर्तिमुत्तमाम् चचार पूर्वा चरितं मृगोत्तमो राजर्षिवर्यैरभिसेवितं यथा। सौमित्रिणा पृष्ठ उदारबुद्धिना रामकथा प्राह पुरातनी सुवा। राज्ञप्रमस्तस्य नृगस्य शापतोद्विजस्य तिर्यक्त्वमथाह राघव। कदाचिदेकान्त उपस्थितं प्रभु रामं रमालालितपादपङ्कजं। सौमित्रिरासाद्वितशुद्धभावन प्रणम्य भक्ता विनयान्वितो ब्रवीत्। त्वं शुद्धबोधोऽसि सर्वदेहिनामात्मास्य दिशोऽसि निराकृतिः स्वयं। प्रतीयसे ज्ञानदृशां महामते पादाब्जभृङ्गायितसङ्गसङ्गिनाम्। अहं प्रपन्नोऽस्मि पदाम्बुजं प्रभो भवापवर्गं तव योगी भावितं। यथाञ्जसाज्ञामपारवारिधिं सुखं तरिष्यामि तथानुसारि माम्। श्रुत्वा च सौमित्रिवचोऽखिलं तदा प्राह प्रपन्नार्तिहरप्रसन्नदी। विज्ञानमज्ञानतमः प्रशान्तये श्रुति प्रपन्नं क्षितिपालभूषणा। आदौ सवर्णाश्रमवर्णितः क्रिया कृत्वा समासादितशुद्धमानस। समाप्य तत्पूर्वमुपात्तसाधनः समाश्रयेत् सद्गुरुमात्मलब्धये। क्रिया शरीरोद्भव हेतु हेतुरादृता प्रिया प्रियोतौ भवतः सुरागिणा। धर्मेतरौ तत्र पुनः शरीरकं पुनः क्रिया चक्रबदिर्यते भव। अज्ञानमयैवास्य हि मूलकारणं तद्दानमेवात्र विधौ विधीयते। विद्धैव तन्नाश विधौ पठीयसि न कर्म तज्जं सविरोधमीरितम्। अज्ञानहानिर्न च रागसंक्षयो भवेत् ततः कर्म सदोषमुद्भवेत्। ततः पुनः संस्मृतिरप्यर्वारिता तस्माद् बुधो ज्ञानविचारवान् भवेत्। ननु क्रियावेदमुखेन चोदिता तथैव विद्या पुरुषार्थसाधनम्। कर्तव्यता प्राणभृतप्रचोदिता विद्या सहायात्वमुपैति सा पुनः। कर्माकृतो दोषमपि श्रुतिर्जगौ तस्मात् सदा कार्यमिदं मुमुक्षुणा। ननु स्वतन्त्रादुवकार्यकारिणी विद्या न किञ्चिन् मनसाप्यपेक्षते। न सत्यकार्योऽपि यद्वदद्वर प्रकाङ्क्षते न्यन्यविकारकादिकान्। तथैव विद्या विदितप्रकाशितर्विशिष्यते कर्मभिरेव मुक्तये। केचिद् वदन्तीति वितर्कवादिनस्तदप्यसदृष्टविरोधकारणात्। देहाभिमानाद् क्रिया विद्या गताहङ्कृतितः प्रसिद्ध्यति। विशुद्धविज्ञानविरोचनाञ्चिता विद्यात्मवृत्तिश्चरणेति भन्यते। उदेति कर्माखिलकारणादिभिर्निहन्ति विद्याखिलकारणादिकम्। तस्मात् त्यजेत् कार्यमशेष तत्सुधिर्विद्या विरोधान्न समुच्चयो भवेत्। आत्मानुसन्धानपरायणा सदा निवृत्ति सर्वेन्द्रियवृत्तिगोचरा। यावत् शरीरादिषु माययात्मधि स्तावद् विधेयो विधिवादकर्मणां। नेतीति वाक्यैरखिलं निषिध्यत ज्ञात्वा परमात्मानमथ त्यजेत् क्रिया। यदा परात्मात्मविवेदभेदकं विज्ञानमात्मन्यभवाति भास्वरं। तदैव माया प्रविलीयतेऽञ्जसा सकारका कारणमात्मसंस्मृते। श्रुति प्रमाणाभिविनाशिता सचा कथं भविष्यत्यपि कार्यकारिणी। विज्ञानमात्रादमलाद्वितीयतस्तस्मादविद्या न पुनर्भविष्यति। यदि स्मनस्ता न पुनः प्रसूयते कर्ताहमस्येति मति कथं भवेत्। तस्मात् स्वतन्त्रा न किमप्यपेक्षते विद्या विमोक्षाय विभाति केवला। सा तैत्तिरीयश्रुतिराह सादरं न्यासं प्रशस्ताखिलकर्मणां स्फुटम्। एतावदित्याह च बाजिनां श्रुतिर्ज्ञानं विमोक्षाय न कर्मसाधनम्। विद्यासमत्वेन तु दर्शितस्त्वया क्रतुर्न दृष्टान्त उदाहरितः सम। फलै पृथक्त्वाद् बहुकारणै क्रतुः संसाध्यते ज्ञानमतो विपर्ययम्।
सम्प्रत्यबाहो ह्ययमित्यमात्मधा रज्ञप्रसिद्धा न तु तत्त्वदर्शिन तस्माद् बुधैस्त्याज्यमविक्रियात्मभिः विधानतः कर्मविधि प्रकाशितम् श्रद्धान्वितस्तत्त्वमसीति वाक्यतो गुरुप्रसादादपि शुद्धमानस विज्ञानचैकात्ममथात्मजीवयो सुखे भवेन्मेरुरिवा प्रकम्पन आदौ पदार्थावगतिरिह कारणं वाक्यार्थविज्ञानविधौ विधानत तत्त्वं पदार्थौ परमात्मजीवका वशीति चैकात्म्यमथानयोर्भवेत् प्रत्यक्परोक्षादिविरोधमात्मनो विहाय संगृह्य तयोत्सिदात्मतां संशोधितां लक्षणया च लक्षितां ज्ञात्वा समात्मानमथाद्वयो भवेत् एकात्मकत्वाज्जहति न सम्भवे तथा जहल्लक्षणता विरोधत सोऽयं पदार्था विभागलक्षणो युज्येत तत्त्वं पदयोरधोषद रसादिपञ्चीकृतभूतसम्भवं भोगालयं दुःखसुखादिकर्मणां शरीरमाद्यन्तवदादिकर्मजं मायामयं स्थूलमुपाधिमात्मन सूक्ष्मं मनोबुद्धिदशेन्द्रियैर्युतं प्राणैरपञ्चीकृतभूतसम्भवं भोक्तुं सुखादेरनुसादनं भवेत् शरीरमन्यद्विदुरात्मनो बुध अनाद्यनिर्वाच्यमपि यः कारणं मायाप्रदानं तु परं शरीरकम् उपाधिवेदात्तु यतः पृथक् स्थितं स्वात्मानमात्मन्यवदारयत् क्रमात् कोशे स्वयं तेषु तु तत्तदाकृतिर्विभाति संगात् स्फटिकोपलो यथा असङ्गरूपो यमजो यतोद्भयो विज्ञायतेऽस्मिन् परितो विचारिते बुद्धिस्त्रिधा वृत्तिरपि दृश्यते स्वप्नादिभेदेन गुणत्रयात्मन संयुन्यतस्मिन् व्यभिचारतो मृषा नित्ये परे ब्रह्मणि केवले शिवे देहेन्द्रिय प्राणमनश्चिदात्मनां संगादजस्रं परिवर्तते धिया वृत्तिस्तमो मूलतयाज्ञलक्षणा यावद्भवेत् तावदसौ भवद्भव नेति प्रमाणेन निराकृताखिलो हृदा समास्वादितचिद्घनामृत त्यजेदशेषं जगतात्तसदृशं पीत्वा यथाम्ब प्रजाति तत्फलम् कदाचिदात्मानमृतो न जायते न क्षीयते नापि विवर्धते नभः निरस्त सर्वातिशय सुखात्मक स्वयं प्रभा सर्वगतो मयद्वय एवं विदे ज्ञानमये सुखात्मके कथं भवो दुःखसमय प्रतीयते अज्ञानतो ध्यासवशात् प्रकाशते अज्ञाने विलीयेत विरोधतक्षणात् यदन्यदन्यत्र विभाव्यते ब्रह्मादध्यासमित्याहुरमुं विपश्चित असर्वभूते हि विभावनं यथा रज्ज्वादिके तद्वदपीश्वरे जगते विकल्पमायारहिते चिदात्मके हंकारे सप्रथमप्रकल्पित अध्यास एवात्मनि सर्वकारणे निरामये ब्रह्मणि केवले परे इच्छादिरागादिसुखादिधार्मिका सदा धियः संसृतिः तव परे यस्मत्प्रसुप्तौ तदभावतः पर सुखस्वरूपेण विभाव्यते हि न अनाद्य विद्योद्भवबुद्धिबिम्बितो जीवप्रकाशोऽयमितीर्यते चित आत्मा धियः साक्षितया पृथक् स्थितो बुद्ध्या परिच्छिन्न परस्य एव हि चिद्बिम्ब साक्षात्मधिया प्रसङ्गतस्ते क्वत्र भासादनलाक्तलोहवत् अन्युन्यमध्यासवशात् प्रतीयते जडा जडत्वं च चिदात्मचेतसो गुरो सकाशादपि वेदवाक्यतः सञ्जात विद्यानुभवो निरीक्षतम् स्वात्मानमात्मस्तमुपाधिवर्जितं त्यजेदशेषं जडमात्मगोचरम् प्रकाशरूपोऽहमजोऽहमद्वयो सकृद्विभातोऽहमतीव निर्मल विशुद्धविज्ञानमयो निरामय सम्पूर्णानन्दमयोऽहमक्रिय सदैव मुक्तोऽहमचिन्त्यशक्तिमान् अतीन्द्रियज्ञानमविक्रियात्मक अनन्तपारोऽहमहर्निशम्बुधैर्विभावितोऽहं हृदि वेदवादिभिः एवं सदात्मानमखण्डितात्मना विचारमाणस्य विशुद्धभावना अन्याद्विद्यामचिरेण कारकैरसायनं यद्वदुपासितं रुज विविक्तासीन उपारतेन्द्रियो विनिर्जितात्मा विमलान्तराशय विभावयेदेकमनन्यसाधनो विज्ञानदृक्केवल आत्मसंस्थित विश्वं यदि तत्परमात्मदर्शनं विलापयेदात्मनि सर्वकारणे पूर्णश्चिदानन्दमयोपतिष्ठते न वेदबाह्यं न च किञ्चिदान्तरम् पूर्वं समाधेरखिलं विचिन्तयेदोङ्कारमात्रं सचराचरं जगत् तदेव वाच्यं प्रणवो हि वाचको विभाव्यते ज्ञानवशान्न बोधत
अकार संज्ञा पुरुषो हि विश्वको ह्युकारस्तैजसीयते क्रमात् प्राज्ञो मकार परिपठ्यते खिलै समाधिपूर्वं न तु तत्ततो भवेत् विश्वं त्वकारं पुरुषं विलापये दुकार मध्ये बहुधा व्यवस्थितं ततो मकारे प्रविलाप्य तैजसं द्वितीयवर्णं प्रवणस्य चान्तिमे मकारमप्यात्मनि चिद्घने परे विलापयेत् प्राज्ञमपि ह्य कारणं सोऽहं परं ब्रह्म सदा विमुक्तिमद्विज्ञानदृङ्मुक्त उपादितो मल एवं सदा जात परात्मभावन स्वानन्दतुष्ट परिविस्मृताखिल आस्ते स नित्यात्मसुखप्रकाशक साक्षात् विमुक्तो चलवारि सिन्धुवत् एवं सदाभ्यस्त समाधियोगिनो निवृत्त सर्वेन्द्रियगोचरस्य हि विनिर्जिता शेषरिपोरहं सदा दृश्यो भवेयं चित् सद्गुणात्मन ध्यात्वैमवात्मानमहर्निशं मुनिस्तिष्ठति सदा मुक्तसमस्तवन्दन प्रारब्धमस्मन्न विभानवर्जितो मध्येव साक्षात् प्रविलीयते ततः आदौ च मध्ये च तथैव चान्ततो भवं विदित्वा भयशोककारणं हित्वा समस्तं विधिबाधचोदितं भवेत् समात्मानमथाखिलात्मिमाम् आत्मन्यभेदेन विभावयन्निदं भवत्यभेदेन मयात्मना तदा यथा जलं वारिनिधौ यथा पयक्षीरे विदद्युम्ननिले यथा नल इत्थं यदीक्षेत हि लोकसंस्मृतो जगन्मृषैवेति विभावयन्मुनि निराकृतत्वात् श्रुतियुक्तिमानतो यथेन्दुवेदो दिशि दिग्भ्रमादय यावन्यपश्येदखिलं मदात्मकं तावन्मदाराधन तत्परो भवेत् श्रद्धालुरत्युर्जितभक्तिलक्षणो यस्तस्य दृश्योऽहं हरनिशं रहस्यमेतच्छ्रुतिसारसंग्रहं माया विनिश्चिन्त्य तबोदितं प्रिय यस्ते तदालोचयतीह बुद्धिमान् समुच्यते पातकराशिवीक्षणात् भ्रातरि यदीदं परिदृश्यते जगन्मामैव सर्वं परिहृत्य चेतसा मद्भावना भावित शुद्धमानस सुखी भवानन्दमयो निरामय यः सेवते माम गुणं गुणात् परं हृदा कदा वा यदि वा गुणात्मकं सोऽहं स्वपादाञ्चितरेणुभिः स्पृशन् पुनाति लोकत्रयं यथा रवि विज्ञानमेतदखिलं श्रुतिसारमेकं वेदान्तवेद्यचरणेन मयैव गीतम् यः श्रद्धया परिपठ्यते गुरुभक्तियुक्तो मद्रूपमेति यदि मद्वचनेषु भक्ति मद्रूपमेति यदि मद्वचनेषु भक्ति भाई लक्ष्मण मानंत प्रभु को माया हुनाले गरी गीता ज्ञान बताई बक्षन भयो विस्तारले राम्ररी त्यही गीता शिवले प्रिया कन भने सदानंद कैलाशमा तर्छन् भक्तहरू पढिकन यही वेदान्त संसारमा तर्छन् भक्तहरू पढिकन यही वेदान्त संसारमा।